सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं हृदसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। एकायनौसौ द्विफलस्त्रिमूलश्चतुरसः पञ्चविदषडात्मा सप्तत्वगष्टविपटो नवाक्षो दशच्छदि द्विखगो ह्यादिवृक्षः। त्वमेक एवास्य सतः प्रसूतिस्त्वं सन्निधानं त्वमनुग्रहश्च त्वन्मायया संवृतचेतसस्त्वां पश्यन्ति नानाविपश्चितो ये। बिभर्षि रूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्त्वापपन्नानि सुखावहानि सतामभद्राणि मुहुःखलानाम्। त्वयम्बुजाक्षाखिलसत्त्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवद्भिम्। स्वयं समूर्तीयसुदुस्तुरं द्युमान् भवार्णवं भीममदप्रसौहृदाः भवत्पदाम्भोरुहनावमत्र ते निधाय याता सदनुग्रहो भवान्। येन्येन विन्दाक्षविमुक्तमानिनस्त्वय्यश्च भावाद्विशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं तत पतयन्त्यधोनादृतयुष्मदङ्ग्रयः। तथा न ते माधव तावकाः क्वचित् भ्रश्यन्ति मार्गात्त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानि कपमूर्धसु प्रभो। सत्त्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोगतपः समाधिभिस्तवार्णहं येन जनः समीहते। सत्त्वं न चेद्धातरिदं निजं भवेत् विज्ञानमज्ञानभिदापमार्जनं गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः। न नामरूपे गुणजन्मकर्मभिर्निरूपितव्ये तव तस्य साक्षिणः मनोवचेभ्याम् अनुमेयवर्त्मनो देवक्रियायां प्रतिपन्त्यथापि हि। शृण्वन् गृह्णन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यत्त्वच्चरणारविन्दयोर् आविष्टचेतान भवाय कल्पते। दिष्ट्या हरेस्या भवतः पदो विभो भारोपनीतस्तव जन्मनेशितो दिष्ट्याङ्कितां त्वत्पदकैषु शोभनै द्रक्ष्यामगान्ध्यां च तवानुकम्पिताम्। न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधस्थितिरप्यविद्यया कृतायतस्त्वयि अभयाश्रयात्मनि। मत्स्याश्वकच्छप नृसिंहवराहहंस राजन्यविप्रविबुधेषु कृतावतार त्वं पासिनस्त्रिभुवनं च यथाधुनेश भारं भुवो हरयदुत्तमवन्दनं ते। दिष्ट्याम्बते कुक्षिगतः परः पुमान् अंशेन साक्षात् भगवान् भवाय न मा भूद्भयं भोजपतेर्मुमूर्षोर्गोप्ता यदूनां भविता त्वमात्मज। Hare Krishna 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 Hare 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 Rama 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 Hare Hare.